Namaste devotees. Today it is a very powerful Amavasya because this is the Amavasya that has come in Kartik Mass. This is the last day of Kartik Mass, and on this day let's listen to a very powerful Guru Dattatreya mantra. By listening to this powerful mantra today with devotion for 108 times each in the morning and evening, Pitradoshas will be removed, negative energies will be destroyed, and protection will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Jai Guru Dattatreya. अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम।
अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम।
अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम
अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम।
अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम।
अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम। अनसूया सती दुग्धा स्वादायेव त्रिरूपतः अवातरदजो योऽपि श्रीदत्तः शरणं मम।